ఏకాంబరేశ్వర స్వాహ జలక్షేత్రాలంకృత అఖిలాండేశ్వర సమేత జంబుకేశ్వర స్వాహ వాయుక్షేత్ర అలంకృత నాన ప్రసన్నాంబిక సమేత కాళహస్తీశ్వర స్వాహ అగ్నిక్షేత్రాలంకృత అద్భుత భుజాంబ సమేత అరుణాచలేశ్వర స్వాహ ఇత్యాది పంచభూత క్షేత్రాలంకృత పార్వతీ పరమేశ్వర అనుగ్రహేణ ఆశీర్వాద సిద్ధ్యర్థస్య యుగజన్మ పూర్వజన్మ జన్మ జన్మాంతిరేషు బాల్యవేషు కౌమార్యం వనవర్తికేషు వ్యాపారష సంపాదిత सकलविध पापदोष निवर्ण सिद्ध्यर्थस्यः अलमेल मंघा समेत मत्स्यावतार कुर्मावतार वामनावतार नरसिंहावतार कल्की अवतार श्रीराम अवतार श्रीकृष्ण अवतार परशुराम अवतार दशरथावतार स्वरूप श्री वेंकटाचलपति प्रसादेन रंगनाथेश्वर स्वामी अनुग्रहेण आशीर्वाद सिद्ध्यर्थस्यः अणिमहासिद्धि लघिमहासिद्धि प्राप्ति सिद्धि प्रगाम्य सिद्धि वरिष्ठ सिद्धि अष्टसिद्धि देवधानम् अष्टविद्या ऐश्वर्य अभिव्यक्ति सिद्ध्यर्थस्यः सरस्वती ब्रह्मा प्रसादेन सद्बुद्धि सद्मंगल सद्विद्या अनुग्रहेण आशीर्वाद सिद्ध्यर्थस्यः वास्तु ब्रह्म वास्तु पुरुष प्रसादेन लोकेन कलालयाश्रम सकलविध वास्तु दोष निवर्ण सिद्ध्यर्थस्यः सकलविध नवग्रह दोष उपद्रव निवारण सिद्ध्यर्थस्यः श्रीमन्महास्ति विनायकमूर्ते अनुग्रहेण आशीर्वाद सिद्ध्यर्थस्यः ओम विनायकाय नमः विग्रहाधाय नमः गौरीपुत्राय नमः स्कंदकृताय नमः हरिहाय नमः बुधाय नमः अध्यक्षाय नमः विजयप्रियाय नमः वाणीवृधाय नमः सर्वसिद्धिप्रदाय नमः सर्वज्ञाय नमः सृष्टिकर्ताय नमः देवाय नमः अनीकरपत्याय नमः शिवाय नमः शुद्धाय नमः बुद्धिप्रियाय नमः शान्ताय नमः ब्रह्मचार्य नमः अजनानाय नमः वेनद्राय नमः मुनिशूद्राय नमः भक्तविक्रमिणाधिकणाय नमः हिरम्भाय नमः शक्तिसंयुधाय नमः लम्बोदराय नमः स्वप्नकर्णाय नमः ग्रहवतीये नमः काम्ये नमः सुलभान्ये नमः खड्गङ्गे नमः शिविष्टाय नमः बिहानहदाय नमः नटिकप्रियाय नमः मोदिकप्रियाय नमः प्रधापतीये नमः आशिमोचनाय नमः मुक्तिप्रदाय नमः मुक्कोडप्रदाय नमः श्रीमन्महाश्री विनायक देवतेभ्यः नमो नमः ओम एवं पुष्पं वेद कुसुमान् भवतीन्द्रं वा पुष्पं कुसुमान् भवति एवं वेद यो भायजनं वेद आयततान् भवति वेदोत्र मंत्र विष्णु सर्पं सत्रं सर्पं श्रावण सर्पं आंदोलिकं सर्पयामि नानाविध वेदोत्र परिमल मंत्र पुष्पं गुहर्पयामि विनायक मूर्तिभ्यो नमो नमः।